దక్షిణామూర్తి స్తోత్రం దక్షిణామూర్తి స్తోత్ర పారాయణం వలన వేటి బాధల నుంచి విముక్తి పొందవచ్చునో చాగంటి గురువు గారు ప్రవచనాలలోనే మనం క్లియర్ గా విందాము రోజూ దక్షిణామూర్తి స్తోత్రం చేసేవాణ్ణి గ్రహం కూడా చదగ కారణం ఏమిటంటే బలహీనంగా ఉన్న గురుగ్రహాన్ని అది బలవంతం చేస్తుంది జాతకం అంత గొప్ప స్తోత్రం ఈ ప్రపంచంలో వాంగ్మయం మొత్తం మీద ఉన్న ఒకే ఒక్క స్తోత్రం దక్షిణామూర్తి స్తోత్రం ఇంకొకటి లేదు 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 అదొక్కటే అంత శక్తివంతం అందుకే శంకరాచార్యుల వారి అంతా ఒకెద్దు సామాన్యుల కోసం ఇచ్చిన దక్షిణామూర్తి స్తోత్రం ఒక్కటి ఒకటి ఆ దక్షిణామూర్తి స్తోత్రాన్ని ఇప్పుడు తెలుసుకుందాము ధ్యానం ఓం మౌనం ख्या प्रकटित परब्रह्मतत्त्वं युवाना वसिष्ठान्तेव सदृशी गणैः आवृतं ब्रह्मनिष्ठैः आचार्येन्द्रं करकलितचिन्मुत्रमानन्दमूर्तिम् स्वात्मा रमम् मुदितवदनं दक्षिणा वटविटपि समीपे भूमिभागे निषन्नं सकलमुनिजनानां ज्ञानदातार मारातु त्रिभुवनगुरुमीशं दक्षिणामूर्तिदेवं जनन मरण दुःखच्छेददक्षं नमामि चित्रं वटतरोर्मूले वृद्धा शिष्या गुरुर्युवाम् गुरोस्तु मौनं व्याख्यानम् शिष्यास्तु छिन्नसञ्चया निदये सर्वविद्यानां विसजे बवरोगिनां। गुरवे सर्वलोकानाम् दक्षिणामूर्तये नमः ॐ नमः प्रणवार्धाय शज्ञानैकमूर्तये निर्मलाय प्रशान्ताय दक्षिणामूर्तये नमः सिद्गनाय महेशाय वटमूलनिवासिने सचिदानन्दरूपाय दक्षिणामूर्तये नमः ईश्वरो गुरुरात्मेति मूर्तिभेदविभागिने व्योमविद्याप्तदेहाय दक्षिणामूर्तये नमः अङ्गुस्ततर्जनी योगमुद्रा व्यासेन योगिनां श्रुत्यर्थं ब्रह्मसि दर्शयन् योगता शिवः ॐ शान्तिः शान्तिः स्तोत्रम् विश्वम् दर्पण दृश्यमाननगरी तुल्यम् निजान्तर्गतम् पश्यन्नात्मनि मायया बहिरिवोद्भूतम् इता निद्रया य साक्षात् कुरुते प्रबोधसमये स्वात्मानमेवाद्वयम् तस्मै श्रीगुरुमूर्तये न मिदम् श्रीदक्षिणामूर्तये बीजस्यान्तरिवाङ्कुरोजगदितम् प्राग्निर्विकल्पं पुनः माया कल्पितदेशकालकलना वैचित्रचित्रीकृतम् मायावीव विजृम्भयत्यपि महायोगी वयः स्वेच्छया तस्मै श्रीगुरुमूर्तये न श्रीदक्षिणामूर्तये यस्यैव स्फुरणं सदात्मकमसत्कल्पार्थकम् भासते साक्षात्त्वमसीतिवेदवचसा यो बोधयत्याश्रितान् यस्साक्षात्करणात् बभेन्न पुनरावृत्तिर्भवाम्बोनितो तस्मै श्रीगुरुमूर्तये न श्रीदक्षिणामूर्तये नाना चित्रकटोदरस्थितमहादीपप्रभास्वरम् ज्ञानं यश्यतु चक्षुराधिकर्णाद्वारा बहिः स्पन्दते जानामीति तमेव तस्तमस्तं जगत् तस्मै श्रीगुरुमूर्तये न म श्रीदक्षिणामूर्तये देहम् प्राणमपि इन्द्रियान्नपि चलाम् बुद्धिञ्च शून्यम् विदुः श्रीबालान्दजडोपमाश्वहमिति भ्रान्ता भृशं वादिनः मायाशक्तिविलासकल्पितमहाव्यामोहसंहारिणे तस्मै श्रीगुरुमूर्तये न मदम् राहु ग्रस्तदिवा करेन्द्रसदृशो माया समाच्छादनात् सन्मात्रः करणोपसंहरणतो यो वोस्तु शुप्ता पुमान् प्रागस्वाप् प्रबोधसमये यः प्रत्यभिज्ञायते तस्मै श्रीगुरुमूर्तये न म इदम् श्री दक्षिणामूर्तये बाल्यादिष्वपि जाग्रदादिषु तथा सर्वा स्ववस्थास्वपि व्यावृत्ता स्वनुवर्तमानमहमित्यन्तः स्फुरन्तं सदा स्वात्मानं प्रकटीकरोति भजतां यो मुद्रया भद्रया तस्मै श्रीगुरुमूर्तये न म इदम् श्रीदक्षिणामूर्तये विश्वं पश्यति कार्यकारणतया स्वस्वामि सम्बन्धतः शिष्याचार्यतया तथैव पितृपुत्राध्यात्मना भेदतः स्वप्ने जाग्रति वाय एष पुरुषोपाया परिभ्रामितः तस्मै श्रीगुरुमूर्तये न मिदम् श्रीदक्षिणामूर्तये लो निलोम्बरमहर्नाथो हिमांशुः पुमान् इत्याभाति चराचरात्मकमिदम् यस्यैव मूर्त्यस्तकम् नान्यत् किञ्चन विद्यते विमृशताम् यस्मात् परस्माद्विभो तस्मै श्रीगुरुमूर्तये न श्रीदक्षिणामूर्तये सर्वात्मत्वमिति स्फुटीकृतमिदं यस्मादमुस्मिन् स्तवे तेना स्वश्रवणात्तदर्थमनना ध्यानात् च सङ्कीर्तनात् सर्वात्मत्वमहाविभूतिसहितं स्यादीश्वरत्वं स्वतः सिद्ध्येतत् पुनरस्तदा परिणतं चैश्वर्यमव्याहतम् इति श्रीमच्छङ्कराचार्यविरचितम् Dakshina Murti Sampurnam Thanks for watching our channel please subscribe and support